प्रद्वयान्तर्योर्यां वटुकैर्विविधैश्च योगिनी बृन्दैः सततं समर्चितायाः सङ्कर्षिण्यः प्रणौमि चरणाब्जम्। तापसयोजनदूरे तस्य समुत्तुङ्गगोपुरोपेतः वाञ्छापूर्त्यै भवताद् वज्रमणिनिकरनिर्मितो वप्रः वरनद्वितीयान्तरतो वासजुषो विहितमधुरसास्वादः रम्भादिविबुधवेश्या रचयन्तु महन्तमस्मदानन्दम्। तत्र सदा प्रवहन्ति तटने वज्राभिधा चिरं जीयात् चटुलोर्मिजालनृत्यत् कलहंसि कुलकलक्वणितपुष्टा रोधसि तस्या रुचिरे वज्रे जयति वज्रभूषाढ्या वज्रप्रधानतोषिता वज्रिमुखत्रिदशविनुतचारित्रा तस्योदीच्यां हरति स्तबकितसुषमावलीढवियदन्तः वैढूर्यरत्नरचितो वैमल्यं दिशतु चेतसो वर्णः अधिमध्यमेतयोः पुनः अम्भाचरणावलम्बितस्वान्तान् कर्कोटकादिनागान् कलयामः किञ्च बलिमुखान्दनुजान्। गन्धवः सङ्ख्ययोजनदूरे गगनोर्ध्वजङ्गिकस्तस्य वासवमणिप्रणीतो वरुणो बहुलयतु वैदुषी विशदां मध्यक्षोण्यमनयोर्महेन्द्रनीलात्मकानि च सरंसि शातोदरी सहयान् भूपालनपि पुनः पुनः प्रणुमः आशुगयोजनदूरे तस्योर्ध्वं कान्तिधवलितदिगन्तः मुक्ताविरचितगात्रो मुहुरस्माकं मुदे भवन्तु वप्रः।